गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वाम् आराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकान् विकलम्। वहत्येनं शौरिः कथमपि सहस्रेण शिरसा हरः संक्षुद्ध्यैनं भजति वसितोद्धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया। भयात्त्रातुं धातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत्। शोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महता। धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुधायोदनरतः। तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपा अपाङ्गाते लब्ध्वा जगदिदमनङ्गो विजयते। क्वनत्काञ्चीधामा करिकलभकुम्भस्तननथा परिक्षीणा मध्ये परिणतशरच्चन्द्रवदना। धनुर्बाणान् पाशं सृणिमपि दधाना करतलैः पुरस्तादास्तान्नः पुरमतितुराहो पुरुषिखा।
सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलया भजन्ति त्वां धन्या कतिचन चिदानन्दलहरी महीमूलाधारे कमपि मणिपूरे हुतवहम् स्थितं स्वादिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपतम् सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयम् स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कृहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भो नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाशत्रिवलयः त्रिरेखाभिः सार्धम् तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यथा लोकौत्सुक्यादमरललना यान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्य पदवी नरं वर्षीयांसं नयनविरसं नर्मसुजडम् तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्त्रस्तशिछया हठात्तृट्यत्काञ्च्यो विगलितधुकूला युवतयः क्षितौ षट्पञ्चाशत् द्विसमधिकपञ्चाशदुदके हुताशे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशत् मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटा वरत्रासत्रानः स्फटिकघटिका पुस्तककरा
सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरीनाह्वनितयः कवीन्द्राणां चेतः कमलवनमालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः विशिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वां मुर्वीं तरुणिमणिमग्नां स्मरति यः भवन्त्यस्त्रस्य त्वन् हरिणशालीननयनाः सहोर्वश्यावश्याः कति न गीर्वाणगणिका मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य तदधो हरार्दं ध्यायेद्यो हरमहिषिते मन्मथकला ससद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगा किरन्तीमङ्गेभ्यः किरणनिकुरम्बामृतरसम् हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः ससर्पानां दर्पं शमयति शकुन्तादिपैव ज्वरप्लुष्टान् दृष्ट्वा या सुखयति सुधाधारसिरया तटिल्लेका तन्वीं तपनशशिवैश्वानरमयी निषन्नां षण्णामप्युपरि कमलानां तव कलाम् महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमाह्लादलहरी भवानि त्वं दासी मयि वितरदृष्टिं सकरुणा मिति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवी मुकुन्द ब्रह्मेन्द्र स्फुटकमकुटर नीराजितपदा
त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भो परमपि शङ्के हृतमभूत्। यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्रः क्षपयते तिरस्कुर्वन्नेतत्स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिव स्तवाज्ञामालभ्य क्षणचलितयो भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वन्मुखलितकरोतंसन्मुकटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिम् विनाशङ्कीनाशो भजति धनदो याति निधनम् वितन्द्री माहेन्द्री विततिरपि सम्मीललतदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पातिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणमशनाध्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यास्तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणी विपद्यन्ते विश्वे विदिशतमखाध्यादिविशदः करालन्यत्क्ष्वेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहपुरः कैटभभिदः कटोरे कोटीरे स्खलसि जहि जम्बारिमुकुटम् प्रणम्रे श्वेतेषु प्रसवमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः घृणिभिरणिमाध्याभिरभिभूतो निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतो महासंवर्ताग्निः
विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनम् स्थितस्तत्तत्स्थिद्धिः प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वान्निर्बन्धा अखिलपुरुषार्थैकघटना स्वतन्त्रं त्वे तन्त्रम् क्षितितलभमवातीतरदिदम् शिवः शक्तिः कामः क्षितिरतरविः शीतकिरणः स्मरोऽहं सः शक्रः तदनु च परामारहरयः अमीहृल्लेखाभिः तिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवता स्मरन् योनिं लक्ष्मीं त्रितयमिदमाधौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबन्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भोः शशिमिहर वक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषी ययमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिः त्वयि परिणतया धायान्नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारम् शिवयुवति भावेन विभृशे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरम् परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या यमाराध्यन् भक्त्या रविशशिशुचीनाम विषये निरालोके लोके निवसति हि बालोकभवनी विशुद्धौ ते शुद्धः स्फटिकविशदं व्योमकजनम् विशुद्धौ ते शुद्धः स्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमानव्यवसिताम्
ययोः कान्त्या यान्त्याः शशिकिरणसारूप्यसरणी विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवित् कमलमकरन्धैकरसिखम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टा दशगुणिता विद्या परिणतिः यदा दत्ते दोषात् गुणमखिलमद्भ्यः पय इव तव स्वादिष्ठानि हुतवहमधिष्ठाय निरतम् तमीडे संवर्तं जननि महतीं तां च समया यदा लोके लोकान् दहति महति क्रोधकलिते धयाद्राया दृष्टिः शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपन्तिस्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणम् निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाताभ्याञ्जज्ञे जनकजननीमज्जगदिधम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमम् हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाच्चूरणशबलं चन्द्रशकलं धनुषौ नासीरं किमित निबध्नाति दिशणा धुनोतु ध्वान्तं नः तुलितदलितेन्दीवरवणम् घनस्निग्धश्लक्ष्णम् चिकुरनिकुरुम्भवं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमतनवाटी विटपिना तनोतु क्षेमन्नस्तव वदन सौन्दर्यलहरी परिवाहस्त्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिभिरमी
द्विषां वृन्दैर्बन्धीकृतमिव नवीनार्ककिरणा अरालैः स्वाभाव्यात् अलिकलवसः श्रीविरलकैः परितन्ते वक्त्रं परिहसति पङ्केरुहरुचिम् दरस्मेरेऽस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ माध्यन्ति स्मरदहनचक्षुर्मधुलिहः ललाटं लावण्यद्युतिविमल भाभाति तव यः द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्यासन्न्यासादुभयमपि सम्भूय चमितः सुधालेपस्यूतिः परिणमतिराकाहिमकरः भ्रुवौ बुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये सव्ये तरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरं मे अहसूते सव्यं तव नयनमर्कात्मकतया त्रियामां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः धरदलितहेमाम्बुजरुचिः समादत्ते सन्ध्यां दिवसनिशयोरन्तरचरीं विशाला कल्याणी स्फुटरुचिरयोध्याकुवलयैः कृपाधारा किमपि मधुरा भोगवतिका अवन्तिदृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भः तबकमकरन्दैकरसिखम् कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरला वसूया संसर्गदलिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो बीता सरसिरुह सौभाग्यजयिनी सुखीषु स्मैर्वाते मयि जननी दृष्टिसकरुणा गते कर्णाभ्यर्णं गरुड इव पक्ष्माणि ददती पुराम्बेतुश्चित्तप्रशमरसे विद्रावणफले
इमे नेत्रे गोत्राधरपतिकुलोत्तंसकलिखे तवाकर्णाकृष्टः मरशरविलासं कलयतः विभक्तत्रैवर्ण्यं वयति करितल्लीलाञ्जनतया विभाति त्वन्नेत्रत्रितयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिण हरिरुद्रानुपरतान् रजःसत्त्वं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुम् त्रयाणां तीर्थानामुपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशाः तवापर्णे कर्णे जपनयन पैशून्यचकिता निलीयन्ते तोये नियतमनिमेषाशपरिकाः इयं च श्रीर्बद्धः चदपुटकवाटं कुवलयम् जहाति प्रत्यूषे निशिच विघटय्य प्रविशति दृशाद्रादीयस्या धरदलितनीलोत्पलरुचा धवीयान् सन्धीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्म्ये वा समकरनिपातो हिमकरः अरालन्ते पाली युगलमगराजन्यतनये न केशामादत्ते कुसुमशरकोदण्डकुतुलकम् तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसे अपाङ्गव्यासङ्गो दिशति शरसन्धानि दशना स्फुरन्नण्ढा भोगप्रतिफलितताटङ्कयुगलाम् चतुश्चक्रं मन्ये तव मुकुं निधं मन्मथरथम् यमारुह्य द्रुह्यत्यवनितरमक्केन्दुचरणम् महावीरो मारः प्रमथ पतये सज्जितवते सरस्वत्या सूक्तिः अमृतलहरी कौशलहरी
पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघाचलितशिरसः कुण्डलगणो जणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासावंशाः तुहिनगिरिवंशध्वजपटी त्वदीयो नेधीयः फलतु फलमस्माकमुचितम् वहन्नन्तर्मुक्ताः शिशिरतरनिश्वासगलितम् समृद्ध्यायत्तांसां बहिरपि च मुक्तामनिगरः प्रकृत्या रक्तायाः तव सुदति दन्तच्छदरुचेः प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनरागादरुणितं तुलामध्यारूढुं कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबता चकोराणामासीदतिरमसतया चञ्चुजडिमा अतस्ते शीतांशोः अमृतलहरीमम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि पृशङ्काञ्चिकदिया अविश्रान्तं पत्युः गुणगणकताम्रेण न जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्चच्च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यान् अपहृतशिश्रस्त्रैः कवचिभिरः निवृत्तैश्चण्डांश त्रिपुरहर निर्माल्य विमुखैः विशाकेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातः तव वदनताम्बूलकबलाः विपञ्च्या गायन्ती विविधमपधानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवा निजाम्बीनां वाणी निचुलयति चोलेन निवृतम् कराग्रेण स्पृष्टं तुहिनगिरिना वत्सलतया गिरीशेनोदस्तं मूरधरपानाकुलतया करग्राह्यं शम्भोः मुखमुकुरवृन्तं गिरिसुते कथङ्कारं ब्रूमः तव चिबुकमौपम्यरहितम्
भुजाश्लेषान्नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा दत्ते मुखकमलनालश्रियमियम् स्वतश्वेता काला गुरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यददोहारलतिका गलेरेकास्तिस्रो गतिगमकगीतैकनिपुणानि विवाहव्यानद्धप्रगुणगुणसंख्या प्रतिभवः विराजन्ते नाना विधिमधुररागाकरभुवा त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणालीमृद्भिनां तव भुजलतानां चतसृणा चतुर्भिः सौन्दर्यं सरसिजभवः स्तौति वदनैः न केभ्यः सन्त्रस्यन् प्रथममदनादन्दकरिपो चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नकानामुद्योत्यैः नवनलिरनारागं विहसता कराणां ते कान्तिं कथय कथयामः कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतरलाक्षारसचनाम् समन्देवी स्कन्दः द्विपवदनपीतं स्तनयुगं तवेदन्नः खेदं हरतु सततं प्रस्नुतमुखम् यदालोक्याशङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन जडिति अमूते वक्षोजा अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्माद् विदितवधू सङ्गरसिकौ कुमारावध्यापि द्विरदवप धनक्रोञ्चदलनौ वहत्यम्बस्तम्बेः मदनुजकुम्भप्रकृतिभिः समारब्धा मुक्ता मणिबिरलमलां हारलतिका कुचाभोगो बिम्बाधररुचिभिरन्तः शबलितम् प्रतापव्यामिश्रां पुरदमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानां
जनिकमनीयः कवयित्या हरक्रोधज्वाला वलिभिरवलीडेन वपुषा गभीरे तेनाभिसरसि कृतसङ्गो मनसिजः समुत्तस्तौ तस्माद् अचलतनये धूमलतिका जनस्थां जानीते तव जननि रोमावलिरति यदेतत्कालिन्दी तनुतरतं रङ्गाकृति शिवे कृशे मध्ये किञ्चिज्जननि तव यद्भाति सुधिया विमर्धादन्योन्यं कुचकलशयोरन्तरगतं तनुभूतं व्योम प्रविशदिव नाभिं कुहरिणीम् स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलाबालं कुण्डं कुसुमशरतेजोहुतभुजः रतैलीलाघारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धे गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटवरेण क्लमजुषो नमन्मूर्तेर्नारीतिलकशनकैस्फुट्यत इव चिरन्ते मध्यस्य त्रुटितटीनि तीरतरुणा समावस्थास्तेम्नो भवतु कुशलं शैलतनये कुचौ सद्यस्विद्यत् अटघटितकूर्पासभिरुधुरयो कषन्तौ धोर्मूले कनककलशाभौ कलयता तव त्रातुम्बङ्गाधलमितीव लङ्गं तनुभुवा त्रिदानद्धं देवी त्रिवलिलवलीवल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजा नितम्बाधाति चित्यत्वैहरणरूपेण निददे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमती नितम्बप्राग्भारः स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदलीखाण्डपटली मुभाभ्यामुरुभ्यामुभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणतिकटिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरि कुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरणगर्भो गिरिसुते निशङ्गौ जङ्गेते विषमविशिको भाडमकृत यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नकाग्रच्छद्मानः सुरमकुटशाणैकनिशिताः
श्रुतीनामूर्धानो ददति तव यौशेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ ययोः पाद्यं पातः पशुपतिजटाजूटतटिनी ययोर्लक्षा लक्ष्मीः अरुणहरि चूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिर सालक्तकवते असूयत्यन्त्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्क्रे कङ्केलितरवे मृषा कृत्वा गौत्रः कलनमतवैलक्ष्यनमितं ललाटे वर्तारं चरणकमले ताडयति ते चिरागन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितः मीशानरिपुणा हिमानी हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणं निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमतिदशुद्धन्तौ समयिना सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदन्ते कीर्तीनां प्रपदमपदं देवि विपदा कथन्नीतं सब्दिः कठिनकमटीकर्परतुला कथं वा बाहुभ्यामुपयमन काले पुरबिधा यदादाय नस्तं दृशदि दयमानेन मनसा न कैर्नाकस्त्रीणां करकमलसङ्कोचशशिबी स्तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण ददताम् दरिद्रेभ्यो भद्रां श्रियमनिशमहत्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी ममन्दं गोसौन्दर्यप्रकरमकरन्दं विकीर्ति तवास्मिन् मन्दा तवकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणः षट्चरणताम् पदन्यासक्रीडा परिचयमिवारब्धुमनसः स्खलन्तस्ते केलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमनिमज्जीरणरनिते चलाधाचक्षाणं चरणकमलं चारुचरिते
गतास्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वर पुरतः शिवस्वच्छाया घटितकपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलरागारुणतया शरीरी शृङ्गारो रसैव दृशां दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीशाभाचित्ते दृशतुपल शोभाकुचतटे वृषन्तन्वी मध्ये पृथुरुरसि झारोहविषे जगत्त्रातुं शम्भोः जयति करुणा काचिदरुणा कलङ्कस्तूरीं रजनीकरबिम्बं जलमयम् कलाभिः कर्पूरिः अरकतकरण्डं निबिडितम् अरस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विदर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्यामर्यादा तरलकरणा नाम सुलभा तथा ह्येते नीताः शतमकमुखा सिद्धिमतुलाम् तव द्वारोपान्तः तिदिरण निमाध्याभिरमराः कलत्रं वैदात्रं कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सती नाम चरमे कुचाभ्यामासङ्गः कुरवकतोरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिण गृहिणीमागमविधो हरेः पत्नीं पद्मां हरसहर अचरीमधृतनया तुरीया कापि त्वं दुरधिगमनिः सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषे कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्नेजनजलम् प्रकृत्या मूकानामपि च कविता कारणतया कदा दत्ते वाणीमककमलाताम्बूलरसता सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयतिरम्येन वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिक्यं रसयति रसं त्वद्भक्तिप्रदम्
भयजनवान् प्रदीपज्वालाभिः वसकरणिराजन्नविधिः सुधासुदेश्चन्द्रोपलजललवैरध्यरचना स्वकीयैरम्बोभिः सलिलनिधसौहित्यकरणम् त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियम् समानीतः पद्भ्यां मणिमुकुरतामम्बरमणि भयादन्तस्तिमितकिरणश्रेणीमसृणः ददाति त्वद्वक्त्रं प्रतिफलनमश्रान्तविकचम् निरातङ्कं चन्द्रान्निजहृदयपङ्केरुहमिव समुद्भूतस्थूलः तनवरमुरुश्चारुहसितम् कटाक्षे कन्दर्पः कतिचन कदम्बद्युतिवपुः हरस्य त्वद्भ्रान्तिं मनसि जनयां स्म विमला भवत्या ये भक्ताः परिणतर्तिरमीषामि यमुमे निधे नित्यस्मरे निरवधिगुणे नीतिनिपुणे निराघातज्ञाने नियमपरिचतैर्कानिलये नियत्या निर्मुक्ते निखिलनिगमान्तस्तुतिपते निरातङ्के नित्ये निगमय ममापि स्तुतिमिमा ॐ तत्सत् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु ॐ शान्ति शान्ति शान्ति